इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी अंतरिक्ष विज्ञान क्रीडा सांस्कृतिक क्षेत्रेषु भारतीयानाम् उपलब्धिषु गर्वं प्रकटितवान्। आकाशवाण्यां स्वस्य मन की बात इत्यस्मिन् कार्यक्रमे प्रधानमन्त्रिणा उक्तं यत् आत्मनिर्भरतायाः माध्यमेन इव 47-उत्तर-2000तमवर्षपर्यन्तं भारतं विकसितराष्ट्रं भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य तमिळ्नाडुराज्यस्य अरियालूरु मण्डले आदि तिरुपतिराय महोत्सवे जनान् सम्बोधितवान्। रक्षामन्त्री राजनाथ सिंहः अद्य प्रतिपादितवान् यत् ऑपरेशन सिन्दूरस्य सफलतायां निर्बाधं विस्तृत व्यवस्था सञ्चालन प्रबन्धनं निर्णायकं कारकम् आसीत्। उत्तराखण्डे अद्य हरिद्वारस्य मानसादेवी मन्दिरं प्रति गच्छति पदयात्रिकमार्गे स्टाम्पेड् इति पदाघातेन 6 जनाः मृताः। अपि च जर्मनीदेशे विश्वविद्यालयक्रीडासु 5000 मीटर परिमित धावन प्रतियोगितायाम् एकलक्रीडिका सीमा पदकविजेत्री प्रथमा भारतीया महिला अभवत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना अंतरिक्ष विज्ञान क्रीडा सांस्कृतिक क्षेत्रेषु भारतीयानाम् उपलब्धिषु गर्वं प्रकटितम्। आकाशवाण्यां स्वस्य मन की बात इत्यस्मिन् कार्यक्रमे राष्ट्रं सम्बोधयन् श्री मोदी भारतीय वायुसेनादलस्य दलनायकस्य शुभांशु शुक्लस्य अंतरिक्षात् प्रत्यागमनस्य विषये उक्तवान्। सः अवलोकितवान् यत् देशे आनन्दस्य तरङ्गः आसीत् यदा भारतीयः अंतरिक्षयात्री पृथिव्यां सुरक्षितरूपेण अवतरितवान् तदा सम्पूर्णः देशः गौरवस्य भावम् अनुभवति स्म। सः अवदत् यत् अधुना बालाः विज्ञानस्य अंतरिक्षस्य च विषये जिज्ञासां प्रकटयन्ति अथ च अंतरिक्षवैज्ञानिकाः अपि भवितुं महत्वाकांक्षां विकासयन्तः सन्ति। स्पेस को लेकर बच्चों में एक नई जिज्ञासा भी जागी। अब छोटे छोटे बच्चे कहते हैं हम भी स्पेस में जाएंगे, हम भी चांद पर उतरेंगे, स्पेस साइंटिस्ट बनेंगे। आपने इंस्पायर मानक अभियान का नाम सुना होगा। यह बच्चों के इनोवेशन को बढ़ावा देने का अभियान है। इसमें हर स्कूल से 5 बच्चे चुने जाते हैं। हर बच्चा एक नया आइडिया लेकर आता है। इससे अब तक लाखों बच्चे जुड़ चुके हैं। श्री मोदी अस्य मासस्य प्रारम्भे दुबई नगरे आयोजिते अन्ताराष्ट्रिय रसायनशास्त्रस्य ओलम्पियाड् क्रीडायां 3 स्वर्णपदकानि 2 रजतपदके 1 कांस्यपदकं च प्राप्य राष्ट्राय गौरवं प्रदातॄणां भारतीयछात्राणां प्रशंसाम् अकरोत्। ते छात्राः देवेश पंकजः, सन्दीप कुची, देवदत्त प्रियदर्शी, उज्ज्वल केसरी च आसन्। प्रधानमन्त्रिणा उक्तं यत् भारतेन गणितजगति अपि स्वस्थानं सुदृढं कृतम्। प्रधानमन्त्रिणा गौरवं प्रकटितं यत् यूनेस्को संस्थया 12 मराठादुर्गाः विश्वरिक्थस्थलाः इति मान्यतां प्राप्तवन्तः। एतेषु महाराष्ट्रे 11 दुर्गाः, तमिळ्नाडुराज्ये च 1 दुर्गः वर्तते। प्रधानमन्त्री मोदी 18-वर्षीयस्य स्वतन्त्रतासेनानी खुदीराम बोसस्य साहसं प्रकाशयन् अगस्त मासः क्रान्तिमासः इति उक्तवान्। सः अवदत् यत् 1969-तमे वर्षे अगस्त मासस्य 11 दिनाङ्के स्वतन्त्रतासेनानी यदा मृत्युमुखं प्रति गच्छन्नासीत् तदा तस्य स्मितमुखमेव दृश्यते स्म। तदा बिहारस्य मुजफ्फरपुरस्य जनानां नेत्रेषु अश्रूणि आसन्, ये कारागारं परितः समागताः आसन् यत्र सः युवा देशभक्तः स्वस्य देशभक्तेः मूल्यं समर्पयति स्म। 1 अगस्त को लोकमान्य बाल गंगाधर तिलक की पुण्यतिथि होती है। इसी महीने 8 अगस्त को गांधी जी के नेतृत्व में भारत छोड़ो आंदोलन की शुरुआत हुई थी। फिर आता है 15 अगस्त, हमारा स्वतंत्रता दिवस। हम अपने स्वतंत्रता सेनानियों को याद करते हैं, उनसे प्रेरणा पाते हैं। हमारी आजादी के साथ देश के बंटवारे की टीस भी जुड़ी हुई है। इसलिए हम 14 अगस्त को विभाजन विभीषिका स्मृति दिवस के रूप में मनाते हैं। भारते वस्त्रं केवलम् आर्थिकक्षेत्रं न अपितु देशस्य सांस्कृतिक वैविध्यस्य प्रतिनिधित्वमपि इति प्रधानमन्त्रिणा उक्तम्। सः प्रसन्नतां प्रकटितवान् यत् वस्त्रपरिधानविपण्यं तीव्रगत्या वर्धते, यत्र ग्रामेषु महिलानां, नगरेषु डिजाइनर समूहानां, वृद्धानां बुनकानां, यूनां च योगदानं मिलित्वा कार्यं करोति।
अधुना भारते 3,000तोऽपि अधिकाः वस्त्र स्टार्टअप्स् इति सक्रियाः सन्ति, येषु बहवः वैश्विकस्तरस्य भारतस्य हस्तकरघा इत्यस्य प्रचारं कुर्वन्ति। श्रीमोदिना उक्तं यत् 47-अधिक-2000तमे वर्षे विकसितभारतस्य मार्गः आत्मनिर्भरतायाः माध्यमेनैव गच्छति। आत्मनिर्भरता भारतस्य आधारः च वोकल फॉर लोकल इत्यस्मिन् अंतर्भवति इति। 2047 के विकसित भारत का रास्ता आत्मनिर्भरता से होकर गुजरता है और आत्मनिर्भर भारत का सबसे बड़ा आधार है वोकल फॉर लोकल। जो चीजें भारत में बनी हो, जिसे बनाने में किसी भारतीय का पसीना बहा हो, वही खरीदे और वही बेचे, ये हमारा संकल्प होना चाहिए। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूस् ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य अपराह्णे तमिळ्नाडुराज्यस्य अरियालूर मण्डले ऐतिहासिकस्य चोळचक्रवर्तेः राजेन्द्र चोळ प्रथमस्य जन्मदिवसस्य अवसरे आदि तिरुपतिराय महोत्सवस्य समापन समारोहं सम्बोधितवान्। अस्मिन् अवसरे वदन् श्रीमोदी अवदत् यत् सः अद्य मण्डलस्य गङ्गैकोण्ड चोळपुरं मन्दिरे 40-100 कोटि भारतीयानां कल्याणाय भारतस्य निरन्तरप्रगतेः च प्रार्थनां कृतवान्। सः अवदत् राजराजचोळस्य राजेन्द्रचोळस्य च नाम भारतस्य परिचयस्य गौरवस्य च पर्यायः अस्ति। एक प्रकार से राजराजा की ये श्रद्धा भूमि है और उस श्रद्धा भूमि में इलिया राजा ने आज जिस प्रकार से शिव भक्ति में हम सबको डुबो दिया, सावन का मास हो, राज राजा की श्रद्धा भूमि हो और इलिया राजा की ये तपस्या हो, कैसा अद्भुत वातावरण। और मैं तो काशी का सांसद हूँ और जब ओम नमः शिवाय सुनता हूँ तो रोंगटे खड़े हो जाते। प्रधानमन्त्रिणा भारतस्य महान् सम्राट् राजेन्द्र चोळ प्रथमः इत्यस्य सम्मानार्थं स्मारकमुद्रा अपि लोकाय समर्पिता। सङ्गीतरचनाकारः इळयराजः अपि अस्मिन् कार्यक्रमे प्रस्तुतिं कृतवान्। तमिळ्नाडुराज्यस्य द्विदिवसीययात्रायाः द्वितीये दिने प्रधानमन्त्री भव्यं रोड शो इति पथप्रदर्शनम् अपि कृतवान्। अवधेयमस्ति यत् अद्यतन उत्सवः राजेन्द्र चोळ प्रथमस्य दक्षिणपूर्व एशिया देशान् प्रति समुद्रीय अभियानस्य यूनेस्को सूचीकृतस्य गङ्गैकोण्ड चोळपुरं मन्दिरस्य निर्माणस्य च सहस्रवर्षपूर्तिं चिह्नीकरोति। रक्षामन्त्री राजनाथसिंहः अद्य प्रतिपादितवान् यत् ऑपरेशन सिन्दूरस्य सफलतायां निर्बाधं विस्तृतव्यवस्थासञ्चालनप्रबन्धनं निर्णायकं कारकमासीत्। अवधेयं यत् मन्त्री वडोदरामूलस्य गतिशक्तिविश्वविद्यालयस्य दीक्षान्तसमारोहं वर्चुअल रूपेण सम्बोधयन्नासीत्। श्रीसिंहः इदं प्रबन्धनं सामरिकमहत्वस्य पृष्ठभूमिद्वारा द्रष्टव्यं न तु केवलं सामग्रीवितरणस्य प्रक्रियारूपेण इति बोधितवान्। श्रीसिंहः देशस्य आर्थिकप्रगतेः लॉजिस्टिक इत्यस्य महत्वं प्रकाशितवान्। मुख्यस्तम्भेषु एतत् अन्यतमम् इत्यपि सः उक्तवान्। उत्तराखण्डे अद्य हरिद्वारस्य मानसादेवी मन्दिरं प्रति गच्छति पदयात्रिकमार्गे स्टाम्पेड् इति पदाघातेन न्यूनातिन्यूनं 6 जनाः प्राणान् त्यक्तवन्तः, 20 जनाः च व्रणिताः। वरिष्ठ पुलिस अधीक्षकः प्रमेन्द्रसिंह डोबालः अवदत् यत् क्षेत्रे विद्युत् प्रवाहस्य प्रसारस्य मिथ्यावार्तायाः अनन्तरम् एषा घटना अभवत्। प्रधानमन्त्री श्री नरेन्द्र मोदी अस्मिन् घटनानुक्रमे जनान् प्राणहानौ दुःखं प्रकटितवान्। सः आहतानां शीघ्रं स्वस्थतायै प्रार्थनां कृत्वा स्थानीयप्रशासनं प्रभावितानां सहायतां करोति इत्यपि सः उक्तवान्। राष्ट्रपतिः द्रौपदी मुर्मुः स्वसन्देशे सर्वेभ्यः शोकग्रस्तपरिवारेभ्यः हृदयस्पर्शी शोकसंवेदनां प्रकटितवती। आहता भक्तानां शीघ्रं स्वस्थतायै च प्रार्थनां कृतवती इति वार्ताः।